गजशास्त्रं समादत्त गृहाण हरिवल्लभे श्री गजलक्ष्मी नमः। दन्तशोधनार्थं दन्तकाष्ठं समर्पयामि। आचमन ॐ प्रयांसि सर्वभूतानां जीवानानन्ददायिनी आचम्य मया दत्त प्रयांसि प्रतिगृह्यता। श्री भगवते नमः। आचमनं समर्पयामि। हरिद्रा स्वर्णवर्णाभा सर्वसौभाग्यदायिनी रात्रसुखार्थशोभार्थं देहि तत् प्रतिगृह्यता। श्री गजलक्ष्मी देव शरीरशुद्ध्यर्थं हरिद्रां समर्पयामि। दर्पण निर्मितं दर्पणं स्वर्ण दर्शनेन प्रयोजन प्रतिबिम्ब दर्शनार्थ दर्पण प्रतिगृह्यता। ॐ भूर्भुवस्सु भगवत्यै नमः। दर्पणं निवेदयामि। कङ्कतिका दिव्या सङ्कोशवार्ते स्वर्णेन निर्मितं मया केशवे न्यासतार्थाय कं तथा प्रतिदह्यता। ॐ भगवते नमः।